हाँ। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वेभ्यः नमः। पूर्वतनसत्रे यदभवत् किञ्चित् स्मरामः। यक्षः मेघम् उद्दिश्य उक्तवान् अस्ति, अलकापुर्यां मदीयं गृहम् एतादृशम् अस्ति। तत्र पार्श्वे क्रीडाशैलम् अस्ति। भवान् तत्र क्रीडाशैलम् आरुह्य अथवा आकाशात् अवतीर्य क्रीडाशैले निषण्णः सन् उपविष्टः सन् मम गृहस्य अन्तः दृष्टिं पातयतु इति उक्तवान् अस्ति। वस्तुतः तदनन्तरं कश्चन श्लोकः अस्ति, तन्वी श्यामा शिखरिदशना पक्वबिम्बाधरोष्ठी मध्ये क्षामा चकितहरिणी प्रेक्षणा निम्ननाभिः इत्यादि इत्यादि। वस्तुतः मेघदूतस्य अत्यन्तं प्रसिद्धः श्लोकः सः अस्ति। सः अत्र स्वीकृतः नास्ति। किमर्थम् इति चेत् तत्र विशिष्य तस्याः सौन्दर्यवर्णनम् अस्ति। कृशकाया अस्ति सा, तस्याः दन्ताः एतादृशाः सन्ति, एकैकोऽपि अवयवः एतादृशः अस्ति इत्यादि सौन्दर्यवर्णनमेव अस्ति। अतः सः श्लोकः परित्यक्तः अस्ति। तदनन्तरश्लोकः अस्ति, अद्य पठनाय एषः श्लोकः अस्ति। तां जानीथाः परिमितकथां जीवितं मे द्वितीयं दूरीभूते मयि सहचरे चक्रवाकीमिवैकाम् गाढोत्कण्ठां गुरुषु दिवसेषु येषु गच्छत्सु बालां जातां मन्ये शिशिरमथितां पद्मिनीं वान्यरूपाम् इति श्लोकः अस्ति। तां जानीथाः परिमितकथां जीवितं मे द्वितीयं दूरीभूते मयि सहचरे चक्रवाकीम् इव एकां गाढोत्कण्ठां गुरुषु दिवसेषु येषु गच्छत्सु बालां जातां मन्ये शिशिरमथितां पद्मिनीं वा अन्यरूपाम् इति पदविभागः। एवं मदीयं गृहम् अस्ति, वातायनात् भवान् दृष्टिं पातयति, तस्याः दर्शनं भवति भवतः। सा इदानीं कथमस्ति, कीदृशीं तां जानातु भवान् इति चेत् सः वदति, तां जानीथाः परिमितकथां। सा पूर्वं बहु भाषते स्म। प्रायः स्त्रियः बहु भाषन्ते, प्रसिद्धिरपि अस्ति। किन्तु सा इदानीं परिमितकथा जाता अस्ति। स्वल्पमेव भाषते। यदत्यन्तम् अनिवार्यतया वक्तव्यं भवति तादृशमेव किञ्चित् वदति। अतः सा इदानीम् अस्ति परिमितकथा अस्ति। पुनः सा अस्ति मम द्वितीयं जीवितं। मदीयाः प्राणाः अत्र सन्ति, जीवितं तु अत्र अस्ति, किन्तु द्वितीयं जीवितम् इत्युक्ते सा एव। मम द्वितीयं जीवितं सा अस्ति। सहचरे मयि दूरीभूते सति, तस्याः सहचरः अहमस्मि। अहमिदानीं दूरीभूतः, दूरे स्थितः अस्मि। मयि दूरीभूते जाते सति सा कथमिव अस्ति इति चेत् एका चक्रवाकी इव अस्ति। चक्रवाकपक्षिणी
अस्याः पक्षिण्याः अथवा चक्रवाकमिथुनस्य एव एतावद् वैशिष्ट्यमस्ति अलङ्कारशास्त्रे तत्र तत्र एषः विषयः आयाति। पतिं विहाय पत्नी न तिष्ठति, पत्नीं विहाय पतिः न तिष्ठति, सर्वदा मिलित्वा एव भवतः। यदा कदाचित् पतिः किञ्चित् दूरं गच्छति चेत् पत्नी नितरां रोदिति। तदेव चक्रवाक्याः वैशिष्ट्यं। तद्वत् एषा इदानीम् एका चक्रवाकी इव अस्ति, अत्यन्तं दुःखतप्ता दुःखपीडिता अस्ति। पुनः तस्याः रूपं कीदृशं जातमस्ति इति चेत् गाढोत्कण्ठा अस्ति सा, तस्याः उत्कण्ठा गाढा अस्ति, तादृशी अस्ति। पुनः एते दिवसाः के इति चेत् इदानीं शैत्यकालस्य दिवसाः सन्ति। गुरुषु दिवसेषु दिवसाः अत्यन्तं गुरवः दीर्घाः सन्ति। एतेषु गुरुषु दिवसेषु गच्छत्सु सत्सु सा बाला कथं जाता अस्ति इति चेत् शिशिरमथिता पद्मिनी इव जाता अस्ति। शिशिरेण शिशिरर्तुकारणेन या मथिता अत्यन्तं पीडिता, शिशिर ऋतुकारणतः पीडिता काचित् पद्मिनी अस्ति। पद्मिन्याः वसन्तकालादिषु अत्यन्तं शोभा भवति, किन्तु शिशिरकाले तु तस्याः शोभा नष्टा भवति। अतः शिशिरमथिता पद्मिनी इव अस्ति। तां मम पत्नीं जानीथाः। शिशिरमथितां पद्मिनीं वा इत्यस्ति। पद्मिनीं वा अन्यरूपाम्। अत्र वा इत्यस्य इव इति अर्थः। इव इत्यर्थेपि वा इति अव्ययस्य प्रयोगः अस्ति। अतः पद्मिनीम् इव स्थितां तां जानीथाः। अथवा अन्यरूपाम् इत्युक्ते तस्याः पूर्वं यत् रूपम् आसीत् तद्रूपम् इदानीं न दृश्यते एव। अतः सा इदानीम् अस्ति अन्यरूपा अस्ति। अतः अन्यरूपां तां मत्पत्नीं जानीथाः त्वम्। तर्हि अन्वयः परिमितकथां मे द्वितीयं जीवितं सहचरे मयि दूरीभूते सति एकां चक्रवाकीं इव गाढोत्कण्ठां येषु गुरुषु दिवसेषु गच्छत्सु गाढोत्कण्ठाम् इदानीम् उत्कण्ठा अधिका भवति तादृशी बालां शिशिरमथितां पद्मिनी इव जातां। शिशिरमथितां पद्मिनीं इव जातां अन्यरूपां तां जानीथाः। तथा सा अस्ति इति अहं मन्ये, तां जानीथाः। सा एवमस्ति इति अहं मन्ये। अहम् इदानीम् उत्प्रेक्षां करोमि, ऊहां करोमि। निश्चयेन सा इदानीं पूर्ववत् नास्ति। अतः सा शिशिरमथिता पद्मिनीव अस्ति इति अहं मन्ये, भवान् तां जानातु। अस्य श्लोकस्य अन्वयः तात्पर्यः। ततः अग्रिमः श्लोकः अस्ति आलोके ते निपतति पुरा सा बलिव्याकुला वा मत्सादृश्यं विरहतनुवा भावगम्यं लिखन्ति पृच्छन्ति वा मधुरवचनां शारिकां पंजरस्थां कच्चित् भर्तुस्मरसि रसिके त्वं हि तस्य प्रियेति। आलोके ते निपतति पुरा सा बलिव्याकुला वा मत्सादृश्यं विरहतनु वा भावगम्यं लिखन्ति
पृच्छन्ति वा मधुरवचनां शारिकां पंजरस्थां कच्चित् भर्तुः स्मरसि रसिके त्वं हि तस्य प्रिया इति। अत्र केवलं सन्धि अस्ति, प्रियेति प्रिया इति। यक्षः वदन् अस्ति भवान् यदा मम पत्नीं पश्यति सा तदा किं कुर्वती भवेत् इति चेत् विरहिणी सती सा कस्मिंश्चित् कार्ये व्यग्रा भवेदेव। यद्यपि महत् दुःखं भवति तथापि किमपि कार्यं कुर्वती स्यात् सा किं कुर्वती भवेत् इति चेत् बलिव्याकुला भवेत्। बलिसमर्पणे सा व्याकुला भवितुमर्हति। बलिः नाम गृहद्वारे पुष्पादीनां समर्पणम् अथवा अक्षतानां समर्पणं पूजारूपेण बलिसमर्पणम् इति कथ्यते। अतः कदाचित् तादृशे बलिकर्मणि व्यापृता भवेत् सा। अतः बलिकर्म व्याकुला सा भवतः आलोके निपतति। अत्र आलोक शब्दस्य भवतः दृष्टिः, भवतः दृष्टिकक्षे सा निपतति इत्युक्ते भवान् ताम् एतादृश्याम् अवस्थायां द्रष्टुं शक्नुयात्। सा भवतः दृष्टिपथे एतादृशी सती निपतति। बलिव्याकुल व्यग्रावासा बलिव्याकुला भवतः आलोके निपतति। एतत् कार्यं कुर्वती स्यात्। अथवा विरहतनु भावगम्यं मत्सादृश्यं लिखन्ति भवतः आलोके निपतति। सा मत्तः दूरे अस्ति तथापि निश्चयेन मामेव स्मरति। तदर्थं सा किं करोति इति चेत् मम चित्रं लिखन्ति स्यात्। मदीयं चित्रमेव लिखन्ति स्यात्। तद् चित्रं कीदृशं चित्रम् इति चेत् मत् सादृश्यं लिखति। मत् सादृश्यं यत्र अस्ति तादृशं किमपि चित्रं लिखन्ति अस्ति। मत् सादृश्यं लिखन्ति अस्ति। तच्च कीदृशं चित्रम् इति चेत् विरहतनु। विरह कारणात् अत्यन्तं तनु कृशम् अस्ति, कृशतां गतम् अस्ति, तादृशं मत् सादृश्यं विरहतनु। तथैव भावगम्यं, भावेन एव गन्तुं शक्यं भावगम्यं चित्रं। फोटो नास्ति, एतद् भावचित्रम् इति कथ्यते। भावगम्यं यदस्ति भावेन गन्तुं योग्यं तादृशं भावगम्यं विरहतनु मत् सादृश्यं चित्ररूपेण लिखन्ति भवतः आलोके निपतति। तथवा अथवा तृतीयं पृच्छन्ति वा मधुरवचनां शारिकां पंजरस्थां। मम गृहे पंजरे एका शारिका अस्ति, पक्षिविशेषः। तत्रापि पक्षिणी शारिका अस्ति। सा पंजरे तिष्ठति। मैना इति वदन्ति इति मन्ये। अतः शारिका अस्ति, पंजरस्था अस्ति। सा कीदृशी इति चेत् मधुरवचना शारिका अस्ति। यदा अन्यः कोऽपि न भवति सा तया शारिकया सह कदाचित् सम्भाषणं करोति। अतः तां शारिकां सा पृच्छन्ती भवति कदाचित् किमिति, अयि रसिके शारिके कच्चित् मम भर्तुः स्मरति। भवती मम भर्तुः स्मरणं करोति किं? भर्तुः स्मरति किं? भर्तारं स्मरति इत्यर्थे भर्तुः स्मरति इति प्रयोगः। एतादृशाः विशिष्टाः प्रयोगाः तत्र तत्र भवन्ति।
भर्तारं स्मरति इत्यर्थे एव भर्तुः स्मरति इति प्रयोगः। तथा किमिति पृच्छति, ये रसिके शारिके कच्चित् भर्तुः स्मरसि, भवती कदाचित् कच्चित् किंचित् मम पतिं स्मरति किं, कच्चित् भर्तुः स्मरसि, किमर्थं स्मरेत् भवती इति चेत् भवती तस्य प्रिया। अहं जानामि सः यदा अत्र आसीत् प्रतिदिनं भवत्यै आहारदानं वा किमपि किमपि करोति स्म, अतः निश्चयेन सः तव प्रियः अस्ति, त्वं च तस्य प्रिया अस्ति। अतः मम पत्युः अपि भवत्याः विषये महान् अनुरागः अस्ति, महत् प्रेम अस्ति, अतः निश्चयेन भवती तं स्मरेतेव। अतः प्रश्नं कुर्वती अस्ति, कच्चित् भर्तुः स्मरसि हि, यस्मात् कारणात् त्वं तस्य प्रिया, एवं पृच्छां कुर्वती स्यात्। अन्वयः तर्हि पुरा नाम आरौ, आरंभे आदौ, बलिव्याकुला वा ते आलोके निपतति। आलोके निपतति इति अन्यत्रापि अध्याहारः करणीयः। अथवा विरहतनु भावगम्यं मत्सादृश्यं लिखन्ती वा आलोके निपतति। अथवा पंजरस्थां मधुरवचनां शारिकां रसिके कच्चित् भर्तुः स्मरसि इति पृच्छन्ति, भवतः आलोके निपतति। किमर्थम् इति चेत् हि यतः त्वं तस्य प्रिया इति। ततः अग्रिमः श्लोकः, उत्संगे वा मलिनवसने सौम्य निक्षिप्य वीणां मद्गोत्राङ्कं विरचितपदं गेयमुद्गातु कामा तन्त्रीमार्द्रां नयनसलिलैः सारयित्वा कथञ्चित् भूयो भूयः स्वयमपि कृतां मूर्छनां विस्मरन्ति। उत्संगे वा मलिनवसने सौम्य निक्षिप्य वीणां मद्गोत्राङ्कं विरचितपदं गेयम् उद्गातु कामा तन्त्रीं आर्द्रां नयनसलिलैः सारयित्वा कथञ्चित् भूयः भूयः स्वयमपि कृतां मूर्छनां विस्मरन्ति। एतस्यापि अन्वयः तत्रैव, भवतः आलोके सा निपतति, एतादृशी भवितुम् अर्हति। कीदृशी इति चेत् उत्संगे वीणां निक्षिप्य, एषा यक्षी अस्ति, सा वीणावादन चतुरा अस्ति, सा सम्यक् वीणावादनं करोति स्म। इदानीमपि कदाचित् वीणावादनं करोति। सामान्यतः वीणावादनं करोति, कर्तुम् उपविशति चेत् सम्यक् सज्जीभूय अलङ्कारादिकं सर्वमपि कृत्वा अनन्तरं वीणां वादयितुम् उपविशन्ति। किन्तु इदानीं सा विरहावस्थायाम् अस्ति, अतः मलिनवसना सती एव, मलिनं वस्त्रं धृत्वा एव, वस्त्रादिविषये तस्याः चिन्तनमेव नास्ति। अतः तस्याः उत्संगः, उत्संगः कीदृशः जातः अस्ति, मलिनवसनः जातः अस्ति। मलिनवसने उत्संगे वीणां निक्षिप्य उपविष्टा भवति। सौम्य इति संबोधनं। हे सौम्य, मलिनवसने उत्संगे वीणां निक्षिप्य किं करोति? वस्तुतः गीतं गातुम् उद्युक्ता। कीदृशं गीतम् इति चेत्
मद्गोत्रांकं विरचित पदं गेयं। गेयं नाम गातुं योग्यं गीतं किञ्चित्। तद् कीदृशं गीतम् इति चेत् मद्गोत्रांकं। गोत्रशब्दस्य नाम इत्यर्थः। मम नाम्ना अंकितं गीतं। संगीतज्ञाः जानन्ति रचनाः एतादृश संगीतनिमित्तम् अपेक्षिताः रचनाः ये कुर्वन्ति ते स्वकीयेषु सर्वेषु पद्येषु अन्ते स्वकीयं नाम अंकितं कुर्वन्ति। कन्नड भाषा विषये चेत् अहं वक्तुं शक्नोमि। पुरन्दरदासः इत्यस्ति, तस्य प्रत्येकं गीते अन्ते पुरन्दरः इति नाम भवति, पुरन्दरः। कनकदासः तत्र कनक इति भवति। एवं स्वस्य नाम्नः अंकितं तत्र कुर्वन्ति। अतः मया किञ्चित् गीतं विरचय्य दत्तमस्ति। तत् कीदृशमस्ति इति चेत् मद्गोत्रांकं गेयं। मम नाम्ना अंकितं गीतं किञ्चित् अस्ति। तत् कीदृशमस्ति इति चेत् विरचित पदं। यत्र पदानि विरचितानि सन्ति, गातुं योग्यं पदं, शब्दाः सन्ति, पुनः गातुं योग्यं विरचित पदमपि अस्ति, तादृशं गेयम् अस्ति। तादृशं गेयम् उद्गातु काम। उच्चैः गातुं सा इच्छति। मम पत्या विरचितं पद्यमस्ति, मया सम्यक् गातव्यम् इति निश्चयं कृत्वा सा सम्यक् प्रयत्नं तु करोति। उद्गातु कामा अस्ति। उच्चैः गातुम् इच्छा सहिता सा यदा भवति, किन्तु तदा किं भवति इति चेत् नेत्राभ्याम् अश्रूणि पतन्ति। अतः नयनसलिलैः तन्त्री आर्द्रा भवति। वीणायां याः तन्त्र्यः सन्ति ताः तन्त्र्यः नयनसलिलैः नेत्रबाष्पैः नेत्राश्रुभिः आर्द्रा भवति। तादृशीं वीणां कथमपि सारयित्वा, तस्य सारणं कृत्वा, किमपि संगीतज्ञाः वदन्ति तत्र विद्यमानं किं शङ्कुसदृशी काचित् रचना भवति, तद् अग्रे अग्रे सारयित्वा तद् कृत्वा श्रुतिः नष्टा यथा न भवेत् तथा सम्यक् कृत्वा कथञ्चित् सारयित्वा भूयो भूयः पुनः पुनः प्रयत्नं कृत्वापि स्वयमपि कृतां मूर्छनां विस्मरन्ती भवति। पत्या गीतं रचितम् अस्ति, अन्ते तस्य नामापि अस्ति, तस्य गानं करणीयमिति इष्टमस्ति, तस्य गीतस्य निमित्तं सा मूर्छनां कृतवती अस्ति। मूर्छना नाम संगीते आरोहावरोहाः मूर्छना शब्देन कथ्यन्ते। संगीते कश्शब्दः कथं गातव्यं सारेगामापदानि इत्यस्ति किल, तेषु सप्तसु केन प्रकारेण किं गातव्यम् आरोह अवरोहणस्य निर्धारणं क्रियते, तदेव मूर्छना इति कथ्यते। पूर्वमेव तया मूर्छना कृता अस्ति, ट्यूनिंग कृतमस्ति, निश्चितमस्ति, स्वयमेव कृतमस्ति, किन्तु सा इदानीं स्वयमपि कृता मूर्छनां विस्मरति। एतादृशीं स्वयमपि कृता मूर्छनां विस्मरन्तीं तां द्रष्टुमर्हति, सा भवतः आलोके निपतति। तर्हि हे सौम्य संबोधनं मलिनवसने उत्संगे, अतीव मलिन वस्त्र सहिते उत्संगे वीणा निक्षिप्य मद्गोत्रांकं मम नाम्ना अंकितं विरचित पदं यत्र पदानि विरचितानि सन्ति तादृशं गेयं नाम गीतं गातुं योग्यं किञ्चित् उद्गातु काम उच्चैः गातुम् इच्छन्ति अपि सा नयनसलिलैः आर्द्रां तन्त्री नेत्रजलैः तन्त्री आर्द्रा भवति, तादृशी वीणा
कथञ्चित् सारयित्वा वीणायाः सारणं कृत्वा व्यवस्थां सम्यक् कल्पयित्वा भूयो भूयः पुनः पुनः प्रयत्नं कृत्वापि स्वयं कृतामपि मूर्छना स्वयमेव सज्जीकृतामपि अवरोहणारोहणादि व्यवस्थां मध्ये मध्ये विस्मरन्ती सा तिष्ठति तादृशी सा भवतः दृष्टिकक्षं दृष्टिपथम् आगच्छेत् इति अस्य श्लोकस्य अर्थः। ततः अन्तिमः श्लोकः अद्यतनकक्षायां शेषान् मासान् विरह दिवसस्थापितस्यावधेर्वा विन्यस्यन्ति भुवि गणनया देहली दत्तपुष्पैः संयोगं वा हृदयनिहितारम्भमास्वादयन्ति प्रायेणैते रमणविरहेषु अङ्गनानां विनोदाः। शेषान् मासान् विरह दिवसस्थापितस्यावधेर्वा विन्यस्यन्ति विरह दिवसस्थापितस्य अवधेः वा विन्यस्यन्ति भुवि गणनया देहली दत्तपुष्पैः संयोगं वा हृदयनिहितारम्भम् आस्वादयन्ति प्रायेण एते रमणविरहेषु अंगनानां विनोदाः। अन्यदेकं कार्यं कुर्वती स्यात् सा यक्षी किमिति चेत् सा दिवसगणनां करोति। पूर्वमपि उक्तमस्ति दिवसगणना तत्परामेकपत्नीम् इति उक्तमस्ति। दिवसानां गणनां कुर्वती भवति। दिवसाः अन्ततो गत्वा अनन्तरं मासान् अपि गणयति। शेषान् मासान् इतः परं कति मासाः शिष्टाः सन्ति इति शेषान् मासान् सा गणयन्ती भवति। विरहस्थापितस्य अवधेः शेषान् मासान् विरहः विरह दिवसः विरहस्य आरंभ दिवसः भवति किल विरह दिवसः तस्मात् स्थापितः अस्ति कश्चन अवधिः। यस्मिन् दिने विरहस्य आरम्भः जातः तस्मात् एकवर्षपर्यन्तं नाम आहत्य 12 मासाः इति विरहस्य अवधिः निश्चितः अस्ति। अतः विरह दिवस स्थापितस्य अवधेः यस्मिन् दिने विरहः जातः अस्ति तस्मिन् दिने आरब्धस्य विरहस्य अवधेः तस्मिन् विरहावधौ कियन्तः मासाः शेषाः सन्ति इति गणना करणीया। अतः विरह दिवस स्थापितस्य अवधेः शेषान् मासान् गणयन्ती भवति। कथं गणयति इति चेत् देहली दत्तपुष्पैः गणनया विन्यस्यन्ति। कथं गणनां करोति इति चेत् सा एकः मासः अतीतः इति स्मरणार्थम् एकं पुष्पं गृहस्य देहल्यां ददाति। देहली दत्तपुष्पैः देहल्यां विन्यस्तैः पुष्पैः गणनया गणनां कुर्वती सा गणनया विन्यस्यति। इत्युक्ते गणनायाः निमित्तम् एवम् एकैकं पुष्पं विन्यस्यन्ती सा गणनां कुर्वती कालं यापयति। पुरातनकाले तु एतादृश गणनां कर्तुं कैलेंडर इत्यादि व्यवस्था नासीत् खलु। गाथा सप्तशती इति किञ्चन काव्यमस्ति। तत्र एक सुन्दरं पद्यमस्ति। पतिः एवमेव प्रवासार्थं गच्छति, पत्नीम् उक्तवान् भवति, सः उक्तवान् वा एषा चिन्तयति कति दिनानि इति गणना करणीया। तदर्थम् एकं दिनं यदा अतीतं भवति भित्तौ एकां रेखां लिखामि इति सा चिन्तयति। यदा एकं दिनं गच्छति अद्य गतः इति चेत् एकां रेखां लिखामि।
द्वितीयं दिनं गतं चेत् पुनः एकां रेखां लिखामि इति चिन्तयति। कविः लिखति अद्य गत इति गणनशीलया प्रथम दिवसे एव कुड्यं रेखाभिः चित्रितम्। एकं दिनं यदा अतीतं तदा एका रेखा लेखनीया इति सङ्कल्पः कृतः आसीत्, किन्तु तस्याः उत्कण्ठा वशात् सा एकवारमेव भित्तौ सर्वत्र रेखाः लिखितवती। एवमेव दिवसगणनायां काचित् व्यवस्था। अत्र मासानां गणनाय विरहावधौ ये मासाः सन्ति तेषां मासानां गणनया देहली दत्त पुष्पैः तादृशीं गणनां रक्षन्ति, गणनया पुष्पाणि विन्यस्यन्ति स्यात् सा। पुनः संयोगं वा हृदय निहितारंभम् आस्वादयन्ति, तथा चिन्तयन्ती अपि सा आवयोः संयोगः जातः इति मनसि कल्पनां करोति। अतः संयोगं, कीदृशं संयोगं? हृदय निहितारंभम्। तस्य संयोगस्य उद्यमः यः अस्ति सः केवलं हृदये निहितः, साक्षात् संयोगः न जातः, कल्पनायामेव अस्ति। अतः हृदय निहितारंभं संयोगं तादृशं संयोगम् आस्वादयन्ती तिष्ठति सा भवतः आलोके निपतति। सो एतादृश त्रयम् उक्त्वा अनन्तरम् अन्ते वदति अर्थान्तरन्यासालङ्कारेण प्रायेणैते रमणविरहेषु अङ्गनानां विनोदाः। विरह दिवसेषु अङ्गनाः महिलाः याः सन्ति तासां विनोदाः एतादृशाः भवन्ति। कीदृशाः विनोदाः इति चेत् दिवसगणनार्थं प्रयत्नकरणं, तादृशी व्यवस्था काचित्, अथवा शारिका इत्यादि पक्षिभिः सह सम्भाषणम्, अथवा अन्यत् किञ्चित् वीणादीनां वादनार्थं प्रयत्नः, एतादृशाः सर्वेपि विरह दिवसेषु अङ्गनानां विनोदाः भवन्ति। कथमपि एतादृशम् आचरन्ति सा कालं यापयितुं यत्नं कुर्वती स्यात्, तादृशी भवतः आलोके निपतति। तर्हि अन्वयः विरह दिवस स्थापितस्य अवधेः शेषान् मासान् देहली दत्त पुष्पैः गणनया भुवि भूम्यां गणनया विन्यस्यन्ति वा हृदय निहितारंभं संयोगम् आस्वादयन्ति वा भवतः आलोके निपतति। तत्रैव अन्वयः स्यात्। किमर्थम् इति चेत् प्रायेण रमणविरहेषु अङ्गनानाम् एते एव विनोदाः भवन्ति इति अस्य श्लोकस्य तात्पर्यम्। अद्यतनं समाप्तम्।